द्युलोक सूर्य वायुवाकाशोदक पृथिव्योः वैश्वानरस्य मूर्ध चक्षुः प्राण मध्य शरीर मूत्रस्थान पादरूपाध्यातव्या इति निरूपितम्। पादरूपाः ध्यातव्याः इत्यर्थः। पृथिव्यः पादरूपाः ध्यातव्याः। एते षट् एतेषु षट् स्थानेषु अनुसन्धेयाः इति स्पष्टरूपेण उपपादनं करोति वैश्वानरविद्या। तत्र पृथक् पृथक् अनुसन्धानमस्ति। नाम द्युलोकानुसन्धानं मूर्ध्नि, एवञ्च आकाशानुसन्धानं वायुवनुसन्धानं सूर्ये चक्षुषि आकाशे प्राणस्य अनुसन्धानम् इत्येवं रूपेण क्रमशः तत्र अनुसन्धानक्रमः दर्शितः। पृथक् पृथक् द्युप्रभृति पर्यायबोधकैः वाक्यैः द्युः इत्यारभ्य पृथिवीपर्यन्तानां, मूर्धा आरभ्य पादपर्यन्तानाम् अनुसन्धानं, तेषाम् अङ्गानामपि प्रत्येकमुपासनं हि तत्र अभिहितं। किमिति तद्वाक्यमपि उपादाय दर्शयति। अत्यन्नं पश्यति प्रियं भवत्यस्य ब्रह्मवर्चसङ्कुले य एतमेवात्मानं वैश्वानरमुपास्ये। एतमेवात्मानं वैश्वानरमुपास्ये इत्युक्त्वा तत्र तत्र अनुसन्धानं यः करोति तत्कृते कदापि अन्ये क्षतिः एव न भवति। नाम यावदायुषम् अन्नपानादिविषये दारिद्र्यमेव न अधितिष्ठति इत्यर्थः। नाम अत्यन्नं पश्यति, अत्यधिकम् अन्नादिकं तदपि यत् प्रियम् अन्नं तदेव। अन्नं पश्यति परंतु अपना रुचिकर तो होनी चाहिए। अपना रुचिकर अन्न भी वो प्राप्त कर लेगा। अत्यन्नं पश्यति प्रियं भवति, प्रियं भुक्त्वा अनुसन्धानमपि ब्रह्मानुसन्धानं वैश्वानरानुसन्धानम्। अतः ब्रह्मानुसन्धानत्वात् ब्रह्मवर्चः प्राप्नोति, तेजस्वी अपि भवति, वर्चस्वी अपि भवति। अनुसन्धानम् अन्नादिविषयकं वर्तते, अतः भोगसामग्रीविषयकमेव। भोगसामग्रीविषयक अनुसन्धानेन विषये एव प्रावण्यता स्यात्। विषये यदि प्रावण्यता भवति तर्हि लौकिको भवति। यदा च लौकिको भवति तदानीं एषः ब्रह्मवर्चस्वी न स्यात्। परन्तु इदानीम् अत्र एवं नास्ति। सर्वत्रापि वैश्वानरानुसन्धानं, यद्यपि अन्नानुसन्धानं तदन्नम् अधिकम् अश्नुते, प्रियम् अश्नुते, परन्तु अनुसन्धानस्य वैश्वानरविषयकत्वात्, परमपुरुषविषयकत्वात्, परब्रह्मविषयकत्वात् प्राप्तम् अन्नमपि विषय प्रावण्याय न कल्पते, अपितु ब्रह्मप्रावण्याय कल्पते, परमपुरुष अनुसन्धानाय कल्पते। यदा च परमपुरुष अनुसन्धानमेव करोति अतः सः ब्रह्मवर्चस्वी च भवति। अतः तत् स्पष्टयन्ति। अस्य ब्रह्मवर्चसं भवति। ब्रह्मवर्चसं केवलम् एतस्य कृते इत्येव न, एतस्मिन् कुले अपि ये भवन्ति तेऽपि प्राप्नुवन्ति। नाम कोऽर्थः? एतत् ब्रह्म अनुसन्धानम् एतस्य रक्तगतं भवति, एतस्य शरीरगतं भवति, भौतिक शरीरपर्यन्तमपि गच्छति, जीन्स् मध्ये आयाति। अतः तत्सन्ततिः अपि ब्रह्मवर्चस्वी कुलरूपेणैव भवति। अतः तत् स्पष्टयन्ति। ब्रह्मवर्चसं कुले य एतमेव आत्मानं वैश्वानरमुपास्ये, तत्कुले ब्रह्मवर्चस्विनामेव जनिर्भवति। तत्तादृशमेव तदीयं कुलमपि पावितं भवति, परिपूतं भवति इत्येवं रूपेण स्पष्टयति।
इति वाक्ये अभिहितम्। एवं सत्युपास्ति शब्दस्य फलवचनस्य च प्रत्येकमुपलभ्यमानत्वात् अंशोपासनम् उचितमिति पूर्वः पक्षः। अत्र प्रत्येकस्मिन्नपि नाम द्युलोकानुसन्धानं तत्र प्राणानां मूर्ध्नि द्युलोकानुसन्धानं तत्कृते एवं फलं वायौ प्राणानुसन्धानं चक्षुषी अनुसन्धानं वायोः तत्कृते एवं फलम् इति सर्वमपि वैश्वानरविद्यायामेव अन्वयं प्रापय्य एकैकस्य अनुसन्धानस्य कृते एकैकं फलमपि स्पष्टरूपेण तत्र कीर्तितम्। यदि एकैकस्य अनुसन्धानस्य कृते एकैकं फलं तर्हि एकैकमेव अनुसन्धानं तत्र कर्तव्यमिति ज्ञायते खलु। अंशानुसन्धानम् इति आपाततः ज्ञायते। अतः स्पष्टयति सत्युपास्ति शब्दस्य उपास्ति शब्दस्य तत्र विद्यमानत्वात् उपाप्ति शब्दे सति इत्यर्थः। उपासनशब्दः तत्र वर्तते, उपासनानुगुणत्वेन रूपेण फलवचनमपि वर्तते। प्रत्येकस्य उपासनस्य कृते प्रत्येकं फलमपि कीर्तितं। यदि प्रत्येकस्य फलस्य अनुसन्धानस्य कृते प्रत्येकं फलम् उपपादितं तर्हि प्रत्येकमेव खलु अनुसन्धानं, तर्हि अंशानुसन्धानमेव खलु। अतः अंशोपासनमेव उचितं। यावद्यावद् अंशोपासनं करोति तावत् तत्तादृशं फलम् अश्नुते इत्येवं रूपेण पूर्वपक्षे प्राप्ते। सिद्धान्ते तु समस्तोपासनमेव मुख्यमित्युच्यते। अत्र यद्यपि अंशतः उपासनस्य कृते फलम् उक्तं तथापि सम्पूर्णोपासनं समस्तोपासनं यद्वर्तते तदेव उचितं। तत् कथमुच्यते? क्रतुवत् दर्शयति च तथा हि दर्शयति च तदुपपादयति। कथम् इति सत्युपास्ति शब्दस्य फलवचनस्य च प्रत्येकमुपलभ्यमानत्वात् अंशोपासनमुचितम् इति पूर्वः पक्षः। तथापि सिद्धान्ते तु समस्तोपासनमेव मुख्यमित्युच्यते। कथं? तथा हि स्पष्टयति। तत्र त्रैलोक्यशरीरतया उपास्यस्य वैश्वानरात्मनः स्वर्लोकादिपृथिव्यन्तानां मूर्धादिपादान्त अवयवत्वम् अभिधाय। वैश्वानरः कः? वैश्वानरः परमपुरुषः, पूर्णपुरुषोत्तमः, परं ब्रह्म। वैश्वानरशब्देन यद्यपि उदरगतः अग्निविशेषः इत्येवं रूपेण उच्यते तथापि त्रैलोक्यशरीरः एषः वैश्वानरः इत्युक्तत्वात् त्रैलोक्यशरीरः इति चेत् विश्वशरीरः इत्यर्थः। त्रैलोक्यं त्रिलोकः लोकत्रयमपि शरीरं यस्य सः त्रैलोक्यशरीरः। त्रैलोक्यशरीरः कः भवितुमर्हति? विश्वरूपः परमपुरुषः पूर्णपुरुषोत्तमः एव भवितुमर्हति। अतः त्रैलोक्यशरीरः इत्युक्तत्वात् सः वैश्वानरः अग्निविशेषः न, अपि तु नारायणः एव, पुरुषोत्तमः एव। तस्यैव उपासनं। यदि तस्यैव उपासनं त्रैलोक्यशरीरः इत्येवं रूपेण उपासनं तदानीं तस्य अंशस्य अनुसन्धानं यदा भवति तदानीं तत्कृते तत्फलम् इति उत्कीर्तितं चेदपि अंशानुसन्धानं तत्र ज्येष्ठं न भवति। समूहिं त्रैलोक्यशरीरं परं ब्रह्म अनुसन्धानमेव तत्र ज्येष्ठं भवति।
अंशोपासनेन अंशोपासनं कृत्वा तत् फलं प्राप्नोति, तेन परब्रह्मानुसन्धानं न भवति। यतोहि अंशतः इत्युक्तत्वात् त्रैलोक्यशरीरः न तत्र अनुसंहितः। त्रैलोक्यशरीरः अनुसंहितः चेदेव वैश्वानर उपासनं पूर्णं भवति, तदानीं परब्रह्मोपासनं पूर्णं भवति। परब्रह्मोपासनम् इत्युक्तत्वात् त्रैलोक्यशरीरः वैश्वानरः इत्युक्तत्वात् पूर्ण अनुसन्धानमेव ज्येष्ठम्। अंशानुसन्धानम् अश्रेष्ठमिति तु न कर्तुं शक्नोति, परन्तु तत् परब्रह्मानुसन्धानं न भवति। तत् वैश्वानरविद्यायाम् उक्तवैश्वानरानुसन्धानं न भवति। कुतः वैश्वानरविद्यायाम् उक्तवैश्वानरानुसन्धानं त्रैलोक्यशरीरस्य अनुसन्धानं, विश्वस्वरूपस्य अनुसन्धानं, पूर्णपुरुषोत्तमस्य परमपुरुषस्य अनुसन्धानं। यदि अंशतः क्रियते तर्हि तत् परब्रह्मानुसन्धानं न भवति, केवलम् अग्निविशेषस्य अनुसन्धानमित्येव भवति। अतः स्पष्टमिति प्रत्येकम् उपलभ्यमानत्वात् अंशोपासनमुचितमिति पूर्वः पक्षस्तु अस्ति, तथापि सिद्धान्ते समस्तोपासनमेव मुख्यमित्युच्यते। कथं? त्रैलोक्यशरीरोपास्यस्य वैश्वानरात्मनः। वैश्वानरात्मा कः इति चेत् वैश्वानरशब्देन उच्यमानः आत्मा परमात्मा कः इति चेत् त्रैलोक्यशरीरः। सः तु परमपुरुषः एव। तत् किं तत्? स्वर्लोकादिपृथिव्यन्तानां, स्वर्लोकादारभ्य पृथिवीपर्यन्तानां सप्तलोकानां, सप्तलोकरूपेण विद्यमानानां एतेषां मूर्धादिपादान्तानां च अनुसन्धानं। यत् स्वर्लोकादिपृथिव्यन्तानां मूर्धादि पादान्त अवयवत्वम् अभिधाय, मूर्धादि पादान्तत्वेन रूपेण अवयवत्वं सप्तलोकरूपेण भवति। पश्यन्तु, अधस्तादपि सप्त इति भवति, अधस्तादपि सप्त, इतः अपि सप्त इति चेत् मध्ये तु सप्तमं पृथिवी एव भवति। भूलोक भुवर्लोक सुवर्लोक अतल वितल सुतलादि सप्त एवं रूपेण भवति चेत् 14 भुवनानामपि अनुसन्धानमत्र भवति। ऊर्ध्वादिपादान्तेषु सप्तलोकानाम् अनुसन्धानम् उपपादयति। तर्हि स एव खलु त्रैलोक्यशरीरः भवितुमर्हति। यस्त्वेतमेवं प्रादेशमात्रम् आत्मानं वैश्वानरमुपास्ते स सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु अन्नमत्ति। एतं प्रादेशमात्रम्, एतस्मिन् प्रदेशमात्रत्वेन रूपेण विद्यमानं तं वैश्वानरम् एवं रूपेण यः उपासनं करोति तत्कृते सर्वत्रापि अन्नोपलब्धिर् भवति। नाम कोऽर्थः? वैश्वानरस्वरूपेण रूपेण भूत्वा सर्वत्रापि लोक अदनयोग्यः परमपुरुषः सः भवति। नाम वैश्वानरशब्देन उच्यमानः सन् तत्र तत्र उदरादिषु सर्वत्रापि विद्यमानः सन् सः परमपुरुषः एव अन्नमत्ति। नाहमन्नम् अध्मि, स एव अन्नमत्ति। अत एव ठाकुर जी जमाड़ से एवं रूपेण आगते। तो एवं रूपेण तथैव अन्तर्यामि निवेदनम् इत्येवं रूपेण शास्त्रे उच्यते। परमपुरुषस्य कृते एव तन्निवेदनं, न तु अस्मत् कृते। नाम स्वशरीरपोषणं न मुख्यं, तत्र आत्मपोषणं मुख्यम्। आत्मपोषणस्य कृते अनुकूलत्वेन रूपेण भूतानां पोषणम् अपेक्षितम्, अतः तत् क्रियते। एवं रूपेण अनुसन्धानस्य सम्प्रदायबद्धस्य अनुसन्धानं दर्शयितुमिव अत्र उपपादयति। सः सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेष्वात्मसु अन्नमत्ति इति सर्वत्र व्यापकत्वेन रूपेण कामचारः। यः एवम् उपासनं करोति सः सर्वत्रापि भवति।
तत्कृते पृथक् रूपेण भोजनस्य अन्नस्य इत्येवं रूपेण व्यवस्था न भवेत्। परमपुरुषस्य कृते यद् निवेदनार्थम् अनुसंहितं तद् एतस्य कृतेपि भवति। अतः यत्र क्वापि एतस्य कृते अन्ने दारिद्र्यमेव न भवति, प्रसादे दारिद्र्यमेव न भवति। अन्न मिल चेत् रेकड़ी वाला मिलेगा, प्रसादे दारिद्र्यमेव न भवति इत्यर्थः। अतः सर्वेषु आत्मसु अन्नमत्ति कामचारत्वेन च अन्न अदनात् ब्रह्मभावात्मकं फलमभीतं। ब्रह्मभावरूपेण भूत्वा एषः अन्नमत्ति। अतः एतस्य कृते कदापि दारिद्र्यं न भवति। तत्र द्युलोकादिरूप मूर्धाद्यवयवोपासनात्, द्युलोकादि आरभ्य अनुसन्धानं पादपर्यन्तं, मूर्धादि अनुसन्धानं तत्र द्युलोके मूर्ध्नि द्युलोकरूपेण अनुसन्धानं, चक्षुषी वायुलोकरूपेण अनुसन्धानम् इत्येवं रूपेण क्रमेण पृथिवीपर्यन्तस्य उपपादनात् भूम्नः एव उपासनं, नाम समस्तस्यैव उपासनम्। अंशोपासनं नास्ति। अंशोपासनेन आंशिकमेव फलं भवति। अंशोपासनेन पूर्णब्रह्म अनुसन्धानं न भवति, केवलं तत्तदंशस्यैव अनुसन्धानं भवति। त्रैलोक्यशरीरस्य वैश्वानरस्य अनुसन्धानमेव इदं न। अतः भूम्नः एव उपासनं जायस्त्वं तदेव प्रामाणिकमपि। प्रामाणिकमिति चेत् श्रुत्युक्तं यदि अनुसन्धानमिति उच्यते तर्हि तदेव भवति। अन्यथा तत् अप्रामाणिकम् अनुसन्धानम्, अंशानुसन्धानमित्याकारकम् अप्रामाणिकम् अनुसन्धानम्। अंशानुसन्धानम् इत्याकारकं किमर्थम् अप्रामाणिकम् अनुसन्धानम् इति चेत् तद् ब्रह्मोपासनमेव न। यतोहि ब्रह्म तु पूर्णम्, एतत्तु अंशानुसन्धानम् अपूर्णानुसन्धानम्। अतः ब्रह्मोपासनमेव न भवितुमर्हति तत्। अतः स्पष्टयन्ति यत्र यद् प्रामाणिकत्वेन ज्येष्ठत्वं तत्रैव ब्रह्मानुभवफलाभिधानात् तत्र अवयवोपासनं फलकीर्तनञ्च क्रतुवद्विवक्षितं। ब्रह्मानुभवफलाभिधानात् फलं किं? ब्रह्मानुभवस्य यत् फलं तदेव फलं। पूर्णानुसन्धानस्य कृतत्वात् पूर्णं कुत्रापि कदापि एतस्य कृते अन्ने दारिद्र्यमेव न भवति। सर्वत्रापि अन्नमश्नुते, सर्वत्रापि कामचारो भवति, सर्वत्रापि यत्किमपि एषः अनुसन्धानपुरस्सरम् उपादातुमर्हति प्रसादरूपेण। अतः फलकीर्तनमपि क्रतुवत् विवक्षितम्। क्रतुवत् कथम्? उपासनवत् इत्यर्थः। किं? वैश्वानरं 12 कपालं निर्वपेत् पुत्रे जाते। पुत्रोत्पत्तिरूपं फलं यदा भवति तदानीं वैश्वानरं 12 कपालं निर्वपेत् इति वदति। 12 पात्रेषु निर्वापणं कुर्यात् अग्नौ आहुत्यर्थम्। तत्रैव यदष्टाकपालो भवति गायत्र्यैवैनं ब्रह्मवर्चसेन पुनाति। अष्टमकपालपर्यन्तं यदि भवति तेनैव एतस्य कृते ब्रह्मवर्चः भवति। ब्रह्मवर्चसा एषः पूतो भवति, नाम पवित्रो भवति इत्यर्थः। सत्यं परमपुरुषस्य अनुसन्धानं करोति चेत् एषः पवित्रो भवत्येव। पश्यन्तु, 12 कपालं कर्तव्यम्, अष्टाकपालाभ्यन्तरे एव एषः पूतो भवति। पश्यन्तु, यदष्टाकपालादिकं तत्फलं च यथा विवक्षितं तद्वत् अष्टाकपालं निर्वपति इत्युच्यते। तत्कृते फलं किमिति चेत् पवित्रं भवति इत्येवं रूपेण।
द्वादशकपालम् इत्येवं रूपेण वदति। तत्कदा इति चेत् यदा पुत्रो जायते इति। पुत्रो जायते इति चेत् कोऽर्थः? पुत्रफलेन पुत्ररूपेण फलेन प्राप्तेन एषः पूर्णः जातः। नाम पुन्नाम्नः नरकादपि एषः उत्तीर्णः अभवत्। सो पूर्णः जातः, पूर्णफलम् इत्यर्थः। तत्पूर्णफलप्राप्तिः द्वादशकपालान् निर्वपति तदा यदा तदानीम् इत्युक्तत्वात् अष्टकपालम् इत्यादिकं यद्भवति तदानीमेव ब्रह्मवर्चसं प्राप्नोति। एवञ्च अनुसन्धानस्य तादृशस्य परमपुरुषविषयकस्य तस्मिन् विद्यमानत्वात् तथा हि समस्तोपासनस्यैव ज्यैष्ठ्यं दर्शयति श्रुतिः। एवञ्च समस्तोपासनं यद्भवति तदेव ज्येष्ठम्। आंशिकमुपासनं यद्वर्तते तत् ज्येष्ठं नास्ति। कुतः? आंशिकोपासनस्य आंशिकफलत्वात् पूर्णफलत्वाभावात्। तदेव ह्यौपमन्यवकं त्वात्मानमुपास्ये प्राचीनयोग्यकं त्वात्मानमुपास्ये दिवमेव भगवो राजन् आदित्यमेव भगवो राजन् इत्यादि प्रतिवचनैः अवयवोपासने अभिहिते। तत्र औपमन्यवकं त्वात्मानं प्राचीनयोग्यकम् आत्मानम्। आत्मोपासनमेव तत्। प्राचीनयोग्यकनामकम् आत्मा तस्य अनुसन्धानम्। औपमन्यवकं नाम उपमन्युसम्बन्धी तद्विषयकम् आत्मानं तादृशम् अनुसन्धानं। तद् एकैक आत्मनः एव अनुसन्धानं, पूर्ण आत्मनः अनुसन्धानं नास्ति, आत्मोपासनं नास्ति, आंशिकम् अनुसन्धानम्। एवमेव तत्र किं भवति? आंशिक अनुसन्धाने दिवमेव भगवो राजन् आदित्यमेव भगवो राजन् नाम आदित्योपासनं, दिवोपासनं, द्यौः अन्तरिक्षलोकः तस्य उपासनं। यद् भगवः इति सम्बोधनं, राजन् इत्यपि सम्बोधनं। हे राजन् दिवमेव, हे राजन् आदित्यमेव। तत्र उपासनम् उक्तं, परन्तु द्यू उपासनम् एवञ्च आदित्योपासनम् इत्येवं रूपेण आंशिकमेव अनुसन्धानं प्रोक्तम्। इत्यादि प्रतिवचनैः अवयवोपासने अभिहिते। तत्तद् अवयव उपासने अभिहिते, अंशोपासने अभिहिते। अंशोपासनं प्रोक्तम्। उक्त्वा अन्ते वदति यः एवं रूपेण पूर्णस्य अनुसन्धानं करोति सः अत्यन्नं पश्यति, कामचारो भवति, कुत्रापि कदापि अन्नदारिद्र्यमेव न अश्नुते इति पूर्णफलं वदति। पूर्णफलं कस्य कृते? पूर्ण अनुसन्धानस्य कृते। अतः अंशोपासनम् उक्त्वा अत्यन्नं पश्यति प्रियम् इत्यादिना तत्र तत्र फलनिर्देशनं कृत्वापि मूर्धात्वेष आत्मनः इति होवाच मूर्धाते व्यपदिश्यद्यन्मां नागमिष्यः इत्यादि वचनैः अनर्थं ब्रवीति। यदि मूर्धात्वेव आत्मनः इति होवाच, आत्मानुसन्धानं मूर्ध्नि एव करोति, केवलम् एकानुसन्धानं करोति, तर्हि एकत्रैव अनुसन्धानं कुर्वन् अत्रैव स्थितः अग्रे न गतवान् अन्य अंशेष्वपि अनुसन्धानं कृत्वा पूर्ण अनुसन्धानपर्यन्तं न अधिरोहणम् अकरोत्, तर्हि किं भवति? तत्रैव अनुसन्धाने भवति, तत्रैव एषः नष्टो भवति। किं नष्टो वदति तत्र? मूर्धाते व्यपतिष्यति यदि मां नागमिष्यः। मूर्धाते व्यपतिष्यत्, तव मूर्धा शिरः एव विशेषेण पतितं भवति।
विशेषेण परितं भवति इति चेत् कोऽर्थः भग्नं भवति, नष्टं भवति। कुतः? केवलम् अंशानुसन्धाने एव वर्तते, पूर्ण अनुसन्धानपर्यन्तं न गतवान्। नाम केवलम् एकलोकानुसन्धाने अस्ति, त्रैलोक्यानुसन्धाने नास्ति। केवलं मूर्धानुसन्धाने एव वर्तते, पादानुसन्धानपर्यन्तं न गतवान्। केवलं तत्र द्युलोक अनुसन्धानमेव करोति, पृथिवी अनुसन्धानपर्यन्तं न गतवान्। अतः अंशानुसन्धानमेव अभवत्। केवलं मूर्ध्न्येव अनुसन्धाने वर्तते, तर्हि तत्रैव स्वीयम् आयुः पूर्णं करोति, स्वस्य नाशः तत्रैव भवति। अतः ते मूर्धा व्यपतिष्यत् यन्मां नागमिष्यः मदुक्तरीत्या पूर्णरूपेण अनुसन्धानं न करोति, परिपूर्ण आत्मानुसन्धानं यावत्पर्यन्तं न करोति तावत्पर्यन्तं तु तव विनाशः एव इत्येवं रूपेण स्पष्टयति। अतः श्रुतिरपि अंशानुसन्धानस्य फलम् आंशिकमेव पूर्णं नास्ति, विनाश एव इत्येवं रूपेण स्पष्टयति। अतः पूर्णानुसन्धानस्य पूर्णं फलम् इत्येवं रूपेणापि उक्तत्वात् अत्र वैश्वानरविद्यायाम् आंशिकमनुसन्धानं न भणितम्, अपि तु पूर्णानुसन्धानमेव उपपादितम् इत्यर्थः। अतः तस्य समस्तोपासनमेव मुख्यं। वैश्वानरविद्यायाम् आंशिकमनुसन्धानं मुख्यं नास्ति, अपि तु समस्तोपासनमेव मुख्यम्। आंशिकमनुसन्धानम् अपेक्षितम्, आंशिक अनुसन्धाने कृते सत्येव पूर्ण अनुसन्धानं भवितुमर्हति, परन्तु आंशिकानुसन्धाने एव स्थिरः न भवेत्, अग्रे गच्छेत्, पूर्णानुसन्धाने गच्छेत्, अन्यथा तस्य विनाशः एव। नाम उपासनफलं सः ब्रह्मप्राप्तिपूर्वकं न अश्नुते इत्यर्थः इति। भूम्नः क्रतुवज्जायस्त्वं तथा हि दर्शयति इति एकसूत्रात्मकम् इदम् अधिकरणं सम्पूर्णम्। अग्रे शब्दादिभेदाधिकरणं, शब्दादिभेदात् इति इदमपि एकसूत्रात्मकमेव अधिकरणम्। तत्र तस्य पारायणं परविद्यानामेकीकरणेन परब्रह्मोपासनम् उत भेदेन इति संशये नानाशाखाश्रुतानामपि विद्यानां वेद्यस्य ब्रह्मणः एकत्वात् एकीकरणेन उपासनमिति प्राप्ते उच्यते। भूमविद्या, दहरविद्योपकोसलविद्या, शाण्डिल्यविद्या, वैश्वानरविद्या, आनन्दमयविद्या, अक्षरविद्यादीनाः अनेकश्रुतिबोध्यानां विद्यानाम् एकीकृत्य अनुष्ठानयोगात् स्वरूपैक्येऽपि परब्रह्मणः गुणभेदाद् विद्याभेदः। यत्र गुणभेदाद् विद्याभेदो नास्ति तत्र स्थानादिभेदाद् विद्याभेदः। विप्रराजादिगुणभेदात् इन्द्रस्य पुरोडाशदानभेदवत् गार्हपत्यस्थानादिभेदात् उपचारभेदवच्च विद्याभेदः उपपन्नः इति निरूपितम्। अतः तस्यैकस्य उपासने नाना प्रकारा विद्या भवन्ति शब्दाद्यनुबन्धभेदात् इति निर्णयः। पुनरधिकरण आरम्भोऽयं ज्ञानस्य अविधेयता निरासार्थः। शब्दादिभेदाधिकरणम्।
परविद्या सा एव परविद्या भवति यस्यां विद्यायां परस्य परमपुरुषस्य परब्रह्मतत्त्वस्य अनुसन्धानं भवति। अन्यथा परविद्या इत्येव नोच्यते। परविद्या इति चेत् परब्रह्मानुसन्धानं भवेत्, तत्र उपासनं। तदानीं परविद्या इत्युच्यते चेत् परब्रह्मोपासनविद्या। तर्हि 32 ब्रह्मविद्याः सर्वाः अपि परस्यैव अनुसन्धानं निर्दिशति, उपदिशति। अतः सर्वत्रापि परस्यैव अनुसन्धानात् सर्वाः अपि विद्याः परविद्याः, एकस्वरूपाः। तर्हि भिन्नभिन्ननामानुसन्धानं किमर्थं? परविद्या इति शब्देन एका एव विद्या भवतु। 32 ब्रह्मविद्याः इति किमर्थं वदन्ति? तदपि नाम्नापि संकीर्तनं कुर्वन्ति। परब्रह्मोपासनं तत्र भवति। सर्वासु परविद्यासु एकैकस्यां विद्यायां परब्रह्मणः अनुसन्धानं भिन्नभिन्नरूपेण भवति। अथवा परब्रह्मानुसन्धानम् एकविधमेव भवति। परविद्या इत्युक्तत्वात् ब्रह्मानुसन्धानमेव, अतः समानमेव सर्वं। भिन्नभिन्न अनुसन्धानम् इत्येवं रूपेण न भवेत्। एकस्यैव अनुसन्धानं न, एकस्यैव अनुसन्धानं, तत्र सन्देहो नास्ति। परन्तु भिन्नभिन्नप्रकारेण एकस्य अनुसन्धानं, अतः विद्याभेदः। एकस्यैव अनुसन्धानं, परन्तु तस्यैव भिन्नभिन्नप्रकारेण अनुसन्धानं। यथा एकस्यैव राज्ञः भिन्नभिन्न उत्सवेषु, भिन्नभिन्नस्थलेषु, भिन्नभिन्न अनुसन्धानेषु भिन्नभिन्नरीत्या दर्शनं भवति। एकस्मिन् उत्सवे यथा आसीत् तथैव अन्यस्मिन् उत्सवे इति न भवति, परन्तु राजा तु एक एव। एवं मन्दिरादिषु परमपुरुषस्य दिव्यमङ्गलविग्रहविशिष्टस्य परमपुरुषस्य अनुसन्धानम् एकस्यैव भवति, परन्तु भिन्नभिन्न उत्सवेषु भिन्नभिन्नप्रकारेण भवति। यदि एकस्यैव तर्हि भिन्नभिन्नप्रकाराः उत्सवः इत्येवं रूपेण एव न भवेत्, एकमेव इति स्यात्। कुछ जगह में उत्सव करते हैं, उत्सव तो एक ही रीत में होता है। पाठोत्सव भी वही है, हाँ, दिवाली भी वही है, कुछ भी प्रकार भेद नहीं, उसमें मजा नहीं आए। अनुसंधाने भेदो नास्ति, परन्तु एकस्यैव अनुसन्धानं। परन्तु एकस्यैव अनुसन्धानं यथा भिन्नभिन्नप्रकारेण भिन्नभिन्न उत्सवेषु क्रियते, तथा एकस्यैव परमपुरुषस्य भिन्नभिन्नविद्यासु भिन्नभिन्नप्रकारेण अनुसन्धानम्। अतः विद्यासु नाम्ना भेदः अपि भवति, अन्यथा नामभेदः अपि न भवेत्। अतः स्पष्टयति अस्मिन् अधिकरणे। परविद्यानाम् एकीकरणेन परब्रह्मोपासनम् उत भेदेन, एकीकरणेनैव उपासनं भेदेन इति संशये नानाशाखाश्रुतानामपि विद्यानां वेद्यस्य परब्रह्मणः एकत्वात् एकीकरणेनैव उपासनं। नाना विद्या नाना शाखा तद्भवति, परन्तु तत्त्वं तु एकमेव। अतः एकस्यैव अनुसन्धानं चेत् एकीकरणमेव अभूत्। अतः एकीकरणेनैव अनुसन्धानं तदेव योग्यम् इति उच्यते चेत् उच्यते न भूमविद्या, दहरविद्या, उपकोसलविद्या। यतोहि शब्दः एव भिन्नभिन्नरूपेण वर्तते। भूमविद्या, उपकोसलविद्या, दहरविद्या, शाण्डिल्यविद्या, इदानीम् अभूत् खलु वैश्वानरविद्या,
इति भिन्नभिन्नरूपेण नामाभिधानम् अक्षरविद्या इति अनेकश्रुतिबोध्यानां विद्यानाम् एताः विद्याः भिन्नभिन्नश्रुतिषु उपपादिताः। भिन्नभिन्नश्रुतिषु इति चेत् भिन्नभिन्नवेदेषु भिन्नभिन्नशाखासु भिन्नभिन्नप्रकरणेषु भिन्नभिन्न ऋषि साक्षात्कृतेषु प्रकरणेषु उपपादिताः भिन्नभिन्नाः विद्याः। कुत्रचित् एका एव विद्या भिन्नभिन्नशाखासु भिन्नभिन्नवेदेषु भिन्नभिन्न ऋषि साक्षात्कारयोग्यत्वेन उपपादनमपि भवति। एकापि विद्या भिन्नभिन्नप्रकरणेपि भवति। विभिन्नाः विद्याः भिन्नभिन्नप्रकरणेषु अपि भवन्ति। एवं रूपेण विद्यानाम् एकीकृत्य अनुष्ठान अयोगात्। एवं रूपेण भिन्नभिन्नविद्यानाम् एकीकृत्य अनुष्ठानं तु न भवितुमर्हति। वैश्वानरविद्यायां वैश्वानरस्वरूपेण द्यु आरभ्य पृथिवीपर्यन्त मूर्धादि पादान्त अनुसन्धानक्रमः तत्र। आदित्यविद्यायाम् आदित्ये तस्मिन् दृष्टि अनुसन्धानं परमपुरुषस्य अनुसन्धानम्। अक्षिविद्यायाम् अक्षिणी अंतरात्मत्वेन रूपेण अनुसन्धानं प्रतिबिम्बत्वेन रूपेण अनुसन्धानम्। अंतर्यामी विद्यायां प्रत्येकस्मिन्नपि अन्तः प्रविश्य नियन्तृत्वेन रूपेण अनुसन्धानम् इति भिन्न भिन्न विद्यासु भिन्न भिन्न प्रकारेण तस्य अनुसन्धानक्रमः वर्तते। यद्यपि एक एव परन्तु भिन्न भिन्न प्रकारेण अनुसन्धानं भवति। अत एव भिन्न भिन्न नामादिकमपि उक्तम्। अन्यथा भिन्न भिन्न नामादि अनुसन्धानस्यापि अपेक्षा नासीत्। सर्वाः अपि ब्रह्मविद्याः। ब्रह्मविद्याशब्देन सर्वासामेव ग्रहणं। 32 ब्रह्मविद्यानां 32 इति संख्यावचनस्य अपि आवश्यकता नास्ति। ब्रह्मविद्या इत्येव स्यात्। अतः स्पष्टयति विद्यानाम् एकीकृत्य अनुष्ठान अयोगात्। भिन्न भिन्न प्रकारेण अनुसन्धानानाम् एकीकृत्य अनुसन्धानं कथं भवति? अन्तः प्रविश्य नियन्तृत्वेन चक्षुरादित्यादि प्रविश्य नियन्तृत्वेन रूपेण आदित्य अन्तर्यामित्वेन रूपेण एवमेव उपकोशलविद्यायां दहरविद्यायां दहराकाशरूपेण सर्वमपि एकीकृत्य अनुसन्धानं तु न भवितुमर्हति। एकीकृत्य अन्ततो गत्वा 32 ब्रह्मविद्यासु उपपादितम् एतदेव परं ब्रह्मतत्त्वं परमपुरुषतत्त्वं पूर्णपुरुषोत्तमरूपं तत्त्वम् इत्येवं रूपेण तु अनुसन्धातुमर्हति। परन्तु एकैकस्यामपि अन्यासाम् अनुसन्धानं सहैव भवेत् चेत् तत्तु न शक्यं, न अनुसन्धानमर्हति। अतः स्पष्टयति यदि स्वरूपैक्येपि स्वरूपे ऐक्यमस्ति, ब्रह्मस्वरूपस्यैव अनुसन्धानम्, अतः ऐक्यमस्ति। ऐक्यमस्ति चेदपि परब्रह्मणः तत्र तत्र विद्यासु गुणभेदात् विद्याभेदः। नाम अन्तः प्रविश्य नियन्तृत्वगुण अनुसन्धानेन सा विद्या भिन्ना। दहरान्तर्वर्तित्वेन रूपेण दहराकाशशब्दवाच्यत्वेन रूपेण अनुसन्धानात् सा विद्या भिन्ना इति गुणभेदात् विद्याभेदः। पश्यतु, विप्रराजादिगुणभेदादिन्द्रस्य एक एव इन्द्रः, एकत्र इन्द्रः विप्ररूपेण आयाति, तदानीं विप्ररूपेण अनुसन्धानम्। एकत्र इन्द्रः राज्ञः राजारूपेण आयाति, एकत्र ऋषिरूपेण आयाति, तदानीं ऋषित्वेन रूपेण अनुसन्धानम्। एक एव पुरुषः, एक एव नटः भिन्न भिन्न नाटकेषु भिन्न भिन्न प्रकारेण समायाति, तदानीं भिन्न भिन्नमेव अनुसन्धानं तस्यैव एकस्यैव।
ज्ञायते स एक एव इत्यपि ज्ञायते, तथापि तस्य प्रकारः भिन्नो भवति, गुणः भिन्नो भवति, तदीय वेशभूषादिकं नाटकेषु भिन्नं भवति। अतः स्पष्टयति अत्र यथा विप्रराजादिगुणभेदादिन्द्रस्य पुरोडाशदानभेदवत्। पुरोडाशे दानं पुरोडाशम् इन्द्राय इत्येव दीयते। एकत्र विप्ररूपेण दीयते तत्रापि पुरोडाशे भेदः, एकत्र इन्द्ररूपेण दीयते तत्रापि पुरोडाशे भेदः, राज्ञः रूपेण दीयते तदानीमपि पुरोडाशे भेदः आहुत्यादिष्वपि। अतः तत्तद्गुणभेदात् विद्याभेदः, गार्हपत्यस्थानभेदादपि अग्नेः भेदः। अग्निः एक एव, गार्हपत्य अग्नौ अस्ति सः अतः गार्हपत्याग्निः, औपसथ्य अग्नौ भवति अतः औपसथ्याग्निः, आहवनीय कुण्डे भवति अतः आहवनीयाग्निः। अग्निः एक एव, चुल्लिकायां भवति तदानीं चुल्लिकाग्निः, जंगल कानने भवति तदानीं सः दावाग्निः, अरण्याग्निः, तदेव श्मशाने भवति तदानीं सः श्मशानाग्निः। तदग्निना न हि पाकादेय भोजनादिकं शक्यं, भोजनाग्निना न हि तत्र परमपुरुषस्य यागशालायाम् अनुसन्धानादिकं शक्यं न भवितुमर्हति। सा अग्निः भिन्ना एव, एषा अग्निः भिन्ना एव, प्रकारः भिन्नः, अग्नित्वेन रूपेण अग्निः एक एव। एवं परब्रह्म पूर्णपुरुषोत्तमत्वेन रूपेण सः अनुसन्धेयः परमपुरुषः एक एव, तथापि तदीयप्रकारभेदात् गुणभेदात् विद्याभेदः अङ्गीकार्यः एव। विप्र गार्हपत्यस्थानादिभेदात् अग्नेः उपचारभेदवत्। गार्हपत्ये भवति चेत् तत्र उपचारः भिन्नः, औपसत्ये भवति चेत् तदानीम् उपचारः भिन्नः। आप जिस स्थान में हो उसके अनुसार अनुसंधान के अनुसार आपके लिए उपचार होगा, स्थानानुगुणत्वेन रूपेण। स्थानात् भ्रष्टः चेत् तदानीं तदुपचारादिकं न भवति, है ना। गवर्नमेंट उसका स्थान से निकल गए तो उनका कार बंगला सब ले लेते हैं। हाँ, स्थान भ्रष्टा न शोभन्ते। गादी निकल गया तो गादी उतरने के बाद कुछ नहीं होगा, साइन भी नहीं लेते क्योंकि दूसरे का साइन से चलता है। अतः तत्स्थानम् इत्येतदस्ति खलु, तत्तत्र प्रधानं नाम सः गुणः, सः प्रकारः। अन्तर्यामित्वानुसन्धानं, दहरादित्यानुसन्धानं, आदित्यान्तर्वर्तित्वानुसन्धानं, अक्षिणी प्रतिबिम्बत्वेन रूपेण अनुसन्धानम् इति अनुसन्धाने भेदो भवति, गुणे भेदः भवति। अतः विद्यायां भेदः स्वीकार्यः एव, भिन्नभिन्नप्रकारेणैव तत् अनुसन्धानम्, एकीकरणेन अनुसन्धानं सर्वासु विद्यासु न भवितुमर्हति इत्यर्थः। अतः अग्नेः उपचारभेदवच्च विद्याभेदः उपपन्नः, विद्यासु भेदः अङ्गीकार्यः एव। अतः तस्य एकस्य उपासनम् एकस्यैव, परन्तु प्रकारः भिन्नः। नानाप्रकारेण एकस्य उपासनं तासु तासु विद्यासु भवति। नानाप्रकाराः विद्याः तदाधारेणैव भवन्ति। शब्दाद्यनुबन्धभेदादिति निर्णयः। तत् कथं निर्णीयते इति चेत् शब्दादि अनुबन्धभेदः तत्र अस्ति। दहरविद्यायाम् उच्यमानः शब्दः एव भिन्नः, दहरविद्यायाम् उच्यमानः गुणः एव भिन्नः, अनुसन्धानप्रकारः एव भिन्नः। अतः तत्र उच्यमानभेदः यो वर्तते, तदाधारेणैव तत्र विद्याभेदः इत्याकारः उच्यते इत्यर्थः इति। एवमेव निर्णयः भवति। पुनरधिकरणारम्भोऽयं ज्ञानस्य विधेयता निरासार्थः।
पुनरधिकरण भिन्नभिन्न अधिकरणरूपेणापि तद् अत एव अनुसन्धानम् इत्याकारकमपि भवति। तदपि किमर्थमिति चेत् ज्ञानस्य विधेयता निरासार्थः। ज्ञानम् इत्याकारकं तत्र विधेयं परं ब्रह्मतत्त्वं परमपुरुषतत्त्वम् उपासनं विधीयते खलु। अत एव उपकोसलविद्यायाः विधानं, शाण्डिल्यविद्यायाः विधिः, सा विधिः विधीयते तत्र, सा विद्या विधीयते, अनुसन्धानार्थम् आदेशः दीयते। सा विधिः अत एव तस्यां विद्यायाम् अनुसन्धानार्थम् उपासकः प्रवृत्तो भवति। अतः अन्तर्यामिविद्यायां प्रवृत्तो भवति, आदित्य अक्षिविद्यायां प्रवृत्तो भवति इति ग्राह्यः। नाना शब्दादिभेदात्, शब्दः भिन्नभिन्नरूपेण भवति, अतः तत्र विद्यासु भेदः वर्तते इति शब्दादिभेदाधिकरणम्। अग्रे विकल्पाधिकरणं, तदग्रिमे वर्गे आरभ्यामः। यत्सर्वं